प्रार्थनया वयम् आरम्भं कुर्मः। हम्म। सर्वे म्यूट् भवेयुः कृपया। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। शुक्लां ब्रह्मविचारसार परमामाद्याय जगद्व्यापिनीं वीणापुस्तकधारिणीम् अभयदां जाड्यान्धकारापहाम्। हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदाम्। सम्प्रति कालिदासस्य रघुवंशस्य प्रथमसर्गस्य अध्ययनम् अस्माभिः क्रियमाणमस्ति। तेषु एतावत् पर्यन्तं 23 श्लोकानाम् अध्ययनं समाप्तम्। गतकक्षायां वयं 22 तथा 23तमः श्लोकः अस्माभिः अधीतः। कविना दिलीपस्य गुणाः वर्णिताः एतयोः श्लोकयोः। ज्ञाने मौनं क्षमा शक्तौ त्यागे श्लाघा विपर्ययः गुणानुबन्धित्वात् तस्य सप्रसवा इव। ज्ञानं मौनं क्षमा शक्तिः त्याग श्लाघा विपर्ययः षड्गुणाः कविना वर्णिताः। एते द्रष्टुम् इति प्रतिभाति यत् ते विरुद्धा इति परस्परं विरुद्धाः तिष्ठन्ति, परन्तु कविः वदति एतादृशं नास्ति। अनुबन्धित्वात् सहयोगं कुर्वन्तः ते दिलीपे तिष्ठन्ति। कथमिव इत्युक्ते सप्रसवाः इव, सोदराः इव। यदा कस्मिंश्चित् परिवारे भ्रातराः भवन्ति, भगिन्यः भवन्ति, ये सप्रसवाः सोदराः सन्ति, समान परिवारे एव तिष्ठन्ति, निवसन्ति, तथा अन्येषां परेषां कृते न किमपि बाधां करोति, परस्परं सहयोगम् आचरन्ति। तादृशमेव एते गुणाः दिलीपे विलसन्ति, तथा च दिलीपस्य शीलं वर्धयति। इदानीं अनन्तरं श्लोके वयं पश्यामः। 23तमे श्लोके सः किं वदति? अनाकृष्टस्य विषयैः विद्यानां पारदर्शवनः तस्य धर्मरतेरासीद् वृद्धत्वं जरसा विना। अनाकृष्टस्य विषयैः, विषयः इत्युक्ते अस्माकं ये इन्द्रियाणि सन्ति, घ्राणेन्द्रिय, स्पर्श, त्वचा, गन्ध, स्पर्श, एतानि इन्द्रियाणि सन्ति, तेषां विषयाः। तथा कर्णस्य विषयः अस्ति शब्द, घ्राणेन्द्रियस्य विषयम् अस्ति किमपि रसं, सुगन्धम् इत्युक्ते। तदनन्तरं जिह्वायाः विषयम् अस्ति रसं, स्पर्श इति त्वचः विषयमस्ति। परन्तु एतेषु विषयेषु षट्सु अपि सः अनाकृष्टः आसीत्। इत्युक्ते दिलीपेन एताः विषयाः वशीकृताः। सः विषयैः पराधीनः न आसीत्, परन्तु तेन विषयाः अधिकृताः, वशीकृताः इति कविः वदति।
पुनश्च विद्यानां पारदृश्वनः। वयं पूर्वस्मिन् कस्मिंश्चित् श्लोके अपि पठितवन्तः। बाल्यकाले एव तेन सर्वाः विद्याः अधीताः। अस्माकं शास्त्रेषु 14 विद्यास्थानानि कथयन्ति। अतः 4 वेदा, 4 उपवेदाः तथा 6 वेदाङ्गानि। 14 विद्यास्थानेषु तेन अध्ययनं कृतम्। सर्वेषु स्थानेषु तेन विद्या प्राप्ता तथा च तेषु पारङ्गतः अभवत्। पारदृश्वनः इत्युक्ते पारङ्गतः। तस्य धर्मरतेरासीत्। धर्मरतेः, तस्य धर्मरतेः, सदा सर्वदा धर्मे एव तस्य रतिः अस्ति, आचरणम् अस्ति। तादृशं सः तस्य धर्मरतेः आसीत्। वृद्धत्वं जरसा विना। तो वृद्धत्वं भवति, परन्तु वयसा वृद्धत्वं न, केवलं ज्ञानवृद्धत्वम् आगच्छति, शीलवृद्धत्वं सः आप्नोति। सः ज्ञाने वृद्धः भवति, शीलवृद्धः भवति, परन्तु वयसा वृद्धः न भवति। यथा यौवावस्थायां सम्प्राप्यापि सः पंडितः भूत्वा सर्वाः विद्याः यथा तेन अधीताः, अनेन सः सर्वेषु जनेषु औन्नत्यं प्राप्नोति इति कविः वदति। इदानीम् अद्यतनश्लोकद्वयं वयं स्वीकुर्मः। दिलीपविषये वयम् आदौ अपि दृष्टवन्तः। स प्रजापालकः, तस्य धर्मः अपि प्रजापालकः आसीत्। सः अपि प्रजाभ्यः एव करं स्वीकृत्य ताभ्यः एव उत्तमानि कार्याणि कृतवान् इति पूर्वस्मिन् कस्मिंश्चित् श्लोके वयं पठितवन्तः। इदानीं 24तमे श्लोके कविः वदति, प्रजानां विनयाधानाद् रक्षणाद् भरणादपि सपिता पितरस्तासां केवलं जन्म हेतवः। प्रजानां विनयाधानात् रक्षणाद् भरणादपि सपिता पितरस्तासां केवलं जन्म हेतवः। सत्या भगिनी, मया सह श्लोकं पठतु कृपया। अहं वदामि, भवती अनुवदतु। एकमेकं पादं स्वीकृत्य वयं पठामः। प्रजानां विनयाधानात्। प्रजानां विनयादानात्। प्रजानां विनयादानात्। रक्षणात् भरणादपि। रक्षणात् भरणादपि। भरणादपि। प्रजानां विनयाधानात् रक्षणात् भरणादपि। प्रजानां विनयादानात् रक्षणात् भरणादपि। प्रजानां विनयादानात् रक्षणात् भरणादपि। सपिता पितरस्तासां। सपिता पितरस्तासां। सपिता पितरस्तासां केवलं जन्म हेतवः। केवलं जन्म हेतवः। केवलं जन्म हेतवः। प्रजानां विनयादानात् रक्षणात् परणादपि सपिता पितरस्तासां केवलं जन्म हेतवः। उत्तमं, धन्यवादः भगिनी। इदानीं पदच्छेद कुर्वन्तु कृपया। पदच्छेदेन वयम् अर्थस्य अवगमनं कुर्मः। अन्म्यूट् भवतु। प्रजानां विनयादानात् रक्षणात् भरणात्
अपि सः पिता पितरः तासां केवलं जन्महेतवः। उत्तमम् उत्तमम्। सन्धि अपि वक्तुं वदतु वदतु अनन्तरं वदामि। विनय विनयात् विनयात् रक्षणात् जश्वसन्धि। विनयादाधानात् अस्ति खलु आदौ। विनय विनयात् विनयाधानात् सवर्णदीर्घसन्धि। विनयादानात् सवर्णदीर्घसन्धि। विनयादानात् रक्षणात् जश्वसन्धि। रक्षणात् भरणादपि जश्वसन्धि। सः विसर्गस्य लोपः। पितरस्तासां विसर्गस्य सकारादेशः। केवलम् अनुस्वारसन्धि। That's all महोदय। जन्महेतवः अलम्। That's all मा वक्तव्यम्। अलम्। आं महोदय अलम्। अस्तु, सः कीदृशः प्रजावत्सलः आसीत् एतस्य उदाहरणं कविः प्रदर्शयति अत्र। प्रजानां विनयात् आधानात्। विनय आधानात् इत्युक्ते प्रजानां शिक्षणं यदा सः कारयति, शिक्षा सम्यक् शिक्षा अपि प्रदास्यति, प्रददाति। इतः आधानम् इत्युक्ते टु एन्फोर्स or to give properly. So he, being the king, he was making sure that his subjects were giving proper education. Okay. Now rakshanat. So bhayabhyah tam tebhyah rakshayati. यः कोऽपि भयम् आगच्छति शत्रुभ्यः वा रोगेभ्यः वा तस्य रक्षणं करणीयं हि तस्य नियमः आसीत्, तस्य धर्मः आसीत्। अत्र सर्वेभ्यः भयेभ्यः प्रजां रक्षणं करोति। भरणादपि। भरणम् इत्युक्ते भोजनं, पानी जलम् आदि इत्युक्ते सम्यक् रीत्या दातव्यम् इति च राजा एव करोति इति राज्यस्य कार्यम् इति सः चिन्तयति। पितुः कर्तव्यं स राजा एव पालयति। सामान्यरीत्या पितुः कर्तव्यं किं? सन्ततिभ्यः सम्यक् शिक्षा दातव्यं, विनयशील ते भवेयुः इति दातव्यं, संस्काराः अपि दातव्याः। ततः अनन्तरं रक्षणम् अपि करणीयं। यत्किमपि रोगः आगच्छति चेत् तेभ्यः अपि रक्षणं करणीयं। कुत्रापि भयम् आगच्छति चेत् तेभ्यः अपि रक्षणं करणीयम्। अनन्तरं भोजनं जलम् आदि इति तु दातव्यं भवति। एतैः सह प्रजानाम् अपि पितातुल्य आसीत्, पितातुल्य अभूत् इति सः वदति। इदानीं यदि राजा पितातुल्य अभूत्, तस्य राजा ये प्रजाः आसन् तेषां पितरः किं कुर्वन्तः स्मः? तेषां किमपि अन्य कर्तव्यं नास्ति, केवलं जन्महेतवः। जन्मः प्रदातृः ते सर्वे, जन्मदातारः। अत्र हेतवः इत्युक्ते कर्तारः। तस्य केवलम् एकं कार्यं, जन्म यदा जन्म ददाति अनन्तरं तेषां न कापि चिन्ता भवति। सर्वकार्याणि राजा एव स्वीकरोति। सम्यक् शिक्षा, तस्य रक्षणं, भरणपोषणम्। अतः पित्रा येन कार्याणि कर्तव्यानि, ये सर्वाणि कार्याणि राजा अथवा राज्यम् एव स्वीकरोति। अतः स वदति स पितातुल्य आसीत्। तर्हि the actual the mother and father, what were they doing? Their main primary concern is to give birth, janma hetavah.
once the birth is given to a child, now their responsibility is over, and the kingdom or the king used to take the responsibility right from providing a value-based education to the proper protection from the shatrus or enemies or from any for a rogue or any evils, and for bharana poshanam, like providing food and shelter and making sure that it is available at a reasonable cost. So these are the qualities of a pita, what a pita is essentially supposed to do. But these qualities were all characteristics were taken care of by King Dilipa. So in that true sense, he became the father of the entire nation or subject. Accordingly, being so, he became the father in true sense, and the actual parents were kevala janmadatarah eva. Once the birth is given, their responsibility ceases. Not in actual sense, but yes, many to the great extent, the kingdom used to take the responsibility of all his subjects. That is the main artha of the shloka. Hope everyone is understanding this shloka. Yat kimapi artha na avagachyati आम् चेत् महोदय कृपया पृच्छतु. महोदय Hindi दातारः फोर्त् दकारः कुत्र? दातारः जन्म जन्मदातार दातार द त थ द तृतीय वर्ण. तृतीयवर्ण अस्तु महोदय. दातृ शब्द दाता दातारौ दातारः. अस्तु, इदानीं सन्धिः अस्माकं वयं कृतवन्तः, तथापि कृष्णप्रिया महोदय कृपया सन्धि इति पठतु अन्म्यूट् भूत्वा. नमस्ते महोदय. नमस्ते, स्वागतम्. विनयाधानात् अधिकं रक्षणात्, रक्षणात् अधिकं भरणात्, भरणात् अधिकम् अपि जस्त्वसन्धि अस्ति. इदानीम् अहं प्रश्नं पृच्छामि, केन कारणेन जस्त्वं भवति? तकारस्य ततदधन ध्यानेन पश्यन्तु, पदानि पश्यन्तु. अत्र तकारस्य स्थले अनन्तरं तकारस्य अनन्तरं किम् अस्ति? तकारस्य अनन्तरं पदद्वयं वदतु. विनयाधानात् रक्षणात् पदद्वयं स्वीकुर्मः. Okay, we'll take two words at the same time. विनयाधानात् अधिकं रक्षणात्. रक्षणात्. इदानीं तकारस्य अनन्तरं किम् अस्ति? अनन्तरं र अस्ति. अन्तस्थः वर्णः. अस्तु, यन्तस्थः अस्ति चेत् यन्तस्थवर्णः अस्ति चेत् तकारं दकारं तकारस्य दकारादेशः. तकारस्य दकारादेशः भवति. तादृशमेव रक्षणात् भरणात्. तकार अनन्तरं भकार. तकारस्य अनन्तरं भकारम् आगच्छति. तकारस्य स्थले दकारस्य दकारं चतुर्थव्यञ्जनं वर्गव्यञ्जनं चतुर्थव्यञ्जनम् अस्ति खलु. 1 2 3 4 प फ ब भ. मृदुव्यञ्जनं तृतीयं चतुर्थं अथवा पञ्चमं वर्ण आगच्छति चेत् जस्त्व भवति. भरणात् अधिकम् अपि तत्र स्वरवर्णः अस्ति. त द भवति. तकारस्य दकारः आदेशः. अत्र महोदय जलान्ते जश् एतत् सूत्रं महोदय तृतीयवर्ण जलां जशो अन्ते इति अन्ते यदा पदे भवति चेत् अन्ते यदा शब्दः भवति हि आगच्छति पदम्. पुनरेकवारं वदतु महोदय.
झलां झषो अन्ते यदा जलं जशो अन्तपद एण्डिङ्ग् अस्ति चेत् आम् महोदय तर्हि वयं अवगतम् कर्तुं शक्नुमः। यदा मध्ये मध्ये अस्ति चेत् झलां झस् झषि, पदस्य मध्ये अस्ति चेत् झलां झस् झषि, अनन्तरं झलां झषो अन्ते। अस्तु। सः अधिकं पिता विसर्गस्य लोपः। पितरः अधिकं तासां विसर्गस्य सकारादेशः। प्रजानां तासां केवलम् अनुस्वारसन्धिः। उत्तमम्। धन्यवादः। इदानीं वाक्यविश्लेषणं तथा विभक्तिः वयं स्वीकुर्मः। वदतु, वक्तुं शक्नोति वा? अन्य कोऽपि प्रयत्नं करोति वा? अहं करोमि महोदय। न अन्य वाणी भगिनी, CS वाणी भगिनी करोतु। नमस्ते महोदय। नमस्ते, स्वागतम्। वाक्यविश्लेषणं तथा विभक्ति। न श्रूयते भगिनी। स्त्रीलिंग न श्रूयते। व्याकरणंशः न। इदानीम् आदौ वयं चिन्वामः खलु तत्र क्रियापदं किमस्ति, ये पदानि प्रथमा विभक्तौ अस्ति वा द्वितीया विभक्तौ अस्ति इति वयं पदं स्वीकुर्मः, चिन्वामः। ओके, सिर्फ विभक्ति बताना है क्या सर? मतलब सिर्फ विभक्ति क्या है? क्रियापद कौन सा है और विभक्ति कौन कौन से पद है, वो कौन कौन से विभक्ति में है, वो बताना है। हाँ, ओके सर। प्रजानाम, सबसे पहले क्रियापद कौन सा है? यहाँ पर दिख रहा है आपको कोई क्रियापद? षष्ठी बहुवचनम सर। नहीं, क्रियापद है कि नहीं है, सबसे पहले आपको क्रियापद बढ़ाना है। जब भी आप अन्वय करेंगे सबसे पहले क्रियापद पकड़ेंगे। अभी हम वाक्य विश्लेषण क्यों कर रहे हैं? क्योंकि हम लोग को अन्वय करना है। तो अन्वय कैसे करेंगे? क्रियापद यहाँ पे कोई नहीं है सर, तो हम लोग उसका अध्याहार करेंगे। अध्याहार, हाँ अध्याहार लगता है। अध्याहार करेंगे तो ये पास्ट टेंस में है, भूतकाल में है, तो हम लोग अभवत कर सकते हैं या अभुवन कर सकते हैं। अभुवन, ओके सर। ठीक है। हाँ। अब इसमें दो आपको यहाँ पर क्रियापद लेने, क्योंकि दो सेंटेंसेस आपको अलग बनेंगे। एक तो पिता के साथ में आप अभवत भी ले सकते हैं, अभूत भी ले सकते हैं। जैसे लुंग लकार में लेंगे तो अभूत होगा। आप स्टैंडर्ड अभी इसमें ही लीजिए, अभवत में लीजिए। पिता के साथ अभवत आएगा और पितरः जब आप लेंगे उसके साथ में अभवम आए। ठीक है। ओके सर। हाँ, तो अभवन आप लीजिए और ये लीजिए। उसके साथ में आप दूसरा, अभी कौन कौन सी विभक्ति में दूसरा है आप बताइए। सर एक्चुअली मैं सिर्फ विभक्ति बताना चाहती हूँ, अन्वय क्रम तो आप ही बताइए सर। नहीं, अन्वय क्रम अभी मैं नहीं पूछ रहा हूँ आपको, आप मुझे सिर्फ विभक्ति बताइए। अन्वय तो आप खुद ब खुद बोलेंगी आप मुझे। ओके ओके सर। प्रजानाम षष्ठी बहुवचनम, विनयाधानात् पंचमी एकवचनम, रक्षणात् भी पंचमी एकवचनम, भरणात् भी पंचमी एकवचनम, अपि अव्ययम है, और सह भी एकवचन, मतलब तत्शब्द है। तत्शब्द प्रथम एक वचनम है सर, प्रथमा विभक्ति एक वचनम। पिता पितृशब्द है, पिता भी कौन से विभक्ति में है? विभक्ति कौन सी हुई? प्रथमा विभक्ति में है। पितरा प्रथमा विभक्ति में ही है। अच्छा, एक वचन है या बहुवचन है? एक वचन है सर। पितरः बहुवचन में है। और तासाम, तासाम मतलब षष्ठी बहुवचनम है सर। और केवल कौन सा लिंग है? कौन सा लिंग है? स्त्रीलिंग है सर, स्त्रीलिंग है। हाँ। और केवलम अव्यय है। और जन्म हेतवः, जन्म हेतु हेतव बहुवचनम सर, प्रथमा विभक्ति बहुवचनम। उत्तम। अब हम लोग इसका अन्वय करने की कोशिश करेंगे। अब देखिए, क्रियापदम आसीत अथवा आसन, जैसे मैंने आपको बोला था, अभूत भी ले सकते हैं और ये आसीत भी ले सकते हैं और आसन भी ले सकते हैं, अभुवन भी ले सकते हैं।
ठीक है, लंग और लंग, मैंने इसमें लंग लकार का प्रयोग किया है। सह पिता पितरः जन्म हेतवः, ये प्रथमा विभक्ति में। पंचमी में है विनयाधानात् रक्षणात् भरणात्। षष्ठी प्रजानां तासाम्, अन्वये अस्ति अपि केवलम्। अस्तु, इदानीं सामान्यार्थः वयं पठितवन्तः। राजा दिलीप हि स्वप्रजानां शिक्षणं भरणं रक्षणं सर्वदा एव अकरोत् इति स एव पिता आसीत्। पितॄणां केवलं जननव्यापारः न तु शिक्षणादिषु। ये तेषाम् ओरिजिनल पितरः सन्ति, तेषां केवलं जनन व्यापारः एव आसीत्। यथा जन्मजातः अनन्तरं तस्य कोऽपि दायित्वं नासीत् इति सामान्य अर्थः। इंग्लिश मीनिंग महोदय, प्रीवियस् वन सेकेंड महोदय, दिलीपस्य अनन्तरं किमर्थं हि इति पदम् उपयोगं? हि इति निपात् अस्ति। हि मद निश्चयेन दिलीप वास् द पिता, निश्चयेन इति अर्थे। अस्तु अस्तु महोदय। There are some nipata used like he, then similar like just to strengthen, to kill. Then there are just to put a stress on a particular what we want to say. So indeed, sort of indeed in English. So being the provider of the value-based education, protection, nourishment to his subject, he was like their father. Their original fathers were responsible for their births only. All other responsibilities were being borne by Dilipa. इदानीं भावार्थं वयं पश्यामः। एतावत् पर्यन्तं शङ्का नास्ति इति मन्ये। न महोदय। पिता इत्यस्य को अर्थः? पाति रक्षति अपत्यम् इति पिता। अपत्यम् इत्युक्ते सन्ततिः, तं पाति तं रक्षति इत्युक्ते सः पिता। पिता पदे पदे सन्ततिं शिक्षयन् तस्य दोषान् परिहरन् च विद्यादाता भवति। पदे पदे, every step he was providing his value-based education and correcting their mistakes at every step. रोगादि भय हेतून् निवारयन् भयत्राता भवति। रोग आदि भय इति कारणानि सन्ति, तान् निवार्य सः भयत्राता भवति। अन्नपानादीनि उपार्जयन् अपत्यस्य पोषकः भवति। So by providing food, shelter, water, everything, he became the provider also. प्रजावत्सलः राजा दिलीपः प्रजानां शिक्षणः रक्षण भरण कार्याणि पितृवत् निर्वहति स्म। इत्यतः पितरः तासां प्रजानां तासां पितरः जन्ममात्रस्य कर्तारः सन्तः स्वसन्ततिं प्रति इतरदायित्वेभ्यः चिन्तामुक्ताः अभवन्। यतो हि दिलीपः सर्वाणि कार्याणि अकरोत्, यथा रक्षणं भरणं शिक्षणं, प्रजानां स्वपितरः तस्य तेषां कोऽपि दायित्वमपि न भवत्। अनन्तरं दायित्वेभ्यः चिन्तामुक्ता अभवत्, न कोऽपि तेषां दायित्वम् आसीत्। उपार्जयन् इत्युक्ते किं महोदय? कुत्र अस्ति? अन्नपानादीनि उपार्जयन्, to provide. Okay, and last one, itara like that sort of itara daitvam, we say na, etc. daitvam, like that, these sort of responsibilities.
And also first line, pita iti dadita pratyayana, pati rakshati iti न apatyam po. तद्धितः पितृ इति शब्दः, पितृ इति पितृ शब्दः, अस्तु महोदय। तद्धित प्रत्ययान्त नास्ति। अर्थः इत्युक्ते पितः, पितुः अर्थः किम् इति मया लिखितमस्ति अत्र। अस्मिन् सन्दर्भे एकः श्लोकः अपि भवति। अन्नदाता भयत्राता विद्यादाता तथैव च जनिता चोपनेता च पंचैते पितरः स्मृताः। There are, in our Shastra, there are 5 types of pitas recorded. So the person who is providing food, ये भोजनं ददाति, यह भोजनं ददाति सः पिता अथवा पिता तुल्य। यदा स्वस्य पिता नास्ति चेत् पितामहः भवेत्, मातामहः भवेत्, ज्येष्ठ भ्राता अपि भवितुम् अर्हति, पिता तुल्य एव भवति। यः भोजनं ददाति, यः भयेभ्यः रक्षणं प्रदास्यति, यः विद्यायाः दानं करोति। पुराकाले किम् आसीत्, इदानीमपि अस्ति, छात्राः गुरुगृहे एव तिष्ठन्तः विद्याम् उपसर्जति खलु, अधिगच्छति। तर्हि 10 वर्षेभ्यः वा 15 वर्षेभ्यः वा तत्र एव निवसन्ति स्म। तर्हि गुरवः किं कुर्वन्ति, गुरवः ताम् अन्नमपि ददाति, भरणं पोषणमपि करोति। तस्मिन् समये ते एव पिता अभवन्, पितरः अभवन्, गुरवः। So there are these types of pita. These person who are doing these responsibilities are called pita. Janita, janmadata, it's also is a pita. Upaneta, upaneta, यह उपनयन संस्कारं करोति। यथा ब्राह्मणाः सन्ति चेत् उपनयनं धारयति खलु, जनेऊ in हिंदी विषये उपनयनं धारयति। यः धारयति सः उपनेता, स धरति द विप्रः, धारयति सः अपि पिता भवति। परन्तु अस्मिन् सन्दर्भे उपनयनं सम्यक् नयति इति भवति। यदा नेतारः सम्यक् कार्याणि कुर्वन्ति सन्ति चेत् तेषामपि नयनं सम्यक् भवति, सर्वान् सम्यक् रीत्या नयति इति वक्तुं शक्नुमः। उपनयनम् इत्युक्ते अर्थद्वयम् अपि वयं स्वीकुर्मः। आदौ तु उपनयन संस्कारः भवति, यत् ये विप्रभ्यः वा अन्य सर्वे कुर्वन्ति इति। अनन्तरम् अर्थमपि वयं स्वीकर्तुं शक्नुमः, सर्वान् सम्यक् रीत्या नयति, स्वस्य संगे स्व नयति, सम्यक् रीत्या सर्व। So he was trying to he carried everyone with him in properly, in a protected manner, so that everyone is happy in their lifetime. तस्य नेतृत्वमपि सम्यक् रीत्या करोति। उपनेता नेता अपि भवितुम् अर्हति। सो यः नेतृत्वं करोति सः नेता भवति, तेषां सम्यक् नेतृत्वम् अपि करोति, अतः सः अपि पिता भवति। स अरिता दिलीपः भोजनं ददाति, अनेन स पिता भवति, रक्षणं करोति, अनेन स पिता भवति, अनन्तरं शिक्षा ददाति, अनेन अपि स पिता भवति। अतः त्रिभिः कार्यैः स पिता अभूत् इति वयं वक्तुं शक्नुमः। अनन्तरम् इदानीं वयं चित्रमाध्यमेन वयं तस्य अन्वयः कुर्मः। पादद्वयं भवति। प्रथमे पादे आसीत् इति क्रियापदम् अस्माभिः अध्याह्रियते। कः आसीत्? अस्माकं कर्ता आवश्यकं खलु। सः आसीत्। सः इत्युक्ते दिलीपः, सः दिलीपः आसीत्। इदानीं कः सः? पिता, सः पिता आसीत्। केषाम् अथवा कासां पिता? प्रजानां पिता, तस्य विशेषणः अस्ति। इदानीं हेतु केन कारणेन, कस्मात् कारणात् स पिता अभूत्? भरणात्।
पुनः रक्षणात्, पुनः विनय आधानात् सः पिता अभूत् इति अर्थः। As he was providing shiksha, as he was protecting, as he was providing food and shelter, he became the pita of his subject. Right? वाणी भगिनी इदानीम् अवगन्तुं शक्नोति वा? हाँ मैंने क्यों आपसे सबसे पहले करवाया था, जैसे आपने अभी यहाँ पर जैसे क्रियापद हम लोग ने किया, बाद में जैसे आप विभक्ति बैठाते जाएंगे उसके साथ में संबंध आपको स्पष्ट होते जाएगा। ओके सर, अवगतं मन्ये, अवगतम्। हाँ, इदानीं तर्हि कः आसीत्? सः आसीत्। सः कः? सः पिता आसीत्। कासां पिता? प्रजानां पिता आसीत्। कस्मात् कारणात् पिता आसीत्? भरणात्, रक्षणात्, विनय आधानात् स पिता भूत् आसीत् इति अर्थः। उषा भगिनी, आपको समझ में आ रहा है? कोई प्रॉब्लम नहीं है? जी समझ आ रहा है जी, अभी धन्यवाद। तक मैंने हिंदी अर्थ के लिए मैं वेट कर रहा हूँ कि कब आप हिंदी अर्थ बोलेंगे। आज तो आपने पूरा हिंदी में अर्थ दे दिया है। एक मिनट। हाँ, निकुंज महोदय हाँ, वदतु भवान्। पाती मीन्स क्या? पाती की मतलब पाती का मतलब है जो प्रोटेक्ट करता है, वो पाती का मतलब रक्षति, जो रक्षा करता है। तो उसमें तो सेंटेंस लिखा है मैं, पाती रक्षति अपत्यम इति पिता, तो वहां पे पाती का मतलब भी रक्षति होगा कि रक्षति भी है? पाती और रक्षति इति पिता। हम लोग जब उसे लिखते हैं, जैसे धातु भी कोई बोलते हैं तो उसका अर्थ के साथ में बोलते हैं। जैसे एक पाती हुआ, पाती का अर्थ क्या? रक्षति। कौन सा पाती? रक्षति। जैसे माँ, हम लोग देव से क्या मांगते हैं? हे भगवान माम पातु, हम मेरी रक्षा करें। इसीलिए हम लोग पाती का मतलब जो पिता अपनी संतति की रक्षा करता है, वो इसको पिता बोलते हैं। इसका ये पिता का अर्थ हुआ। अभी हम लोग दूसरा स्टांजा लेते हैं, आसन। अब आसन हो गया, बहुवचन में है, तो उसका कर्ता भी बहुवचन में होगा। कौन सा बहुवचन में करता है? सर एक मिनट सर। हाँ बोलिए सर। यहाँ पे आपने जैसे बताया कि कह सह लिया है आपने, उसकी जगह हम लोग कीदृश सह नहीं ले सकते हैं क्या? पिता इव, क्योंकि वो डायरेक्टली तो पिता नहीं है ना, पिता के समान है ना। हाँ समान है वो, इसीलिए आप किमेव भी ले सकते हैं आप, और कहा इव भी ले सकते हैं। कीदृशः सह, कीदृशः सह, तो कीदृशः सन आप ले सकते हैं। आपकी विवक्षा है, इसमें कोई फिक्स रूल नहीं है कि आपको यही करना है जो मैं बता रहा हूँ। ओके सर, ओके। हाँ, धन्यवाद। मेन चीज है कि आपको अर्थ समझ में आना चाहिए। ओके। ठीक है, आप उसको पिता का आगे बैठा है पीछे बैठा है, कोई फर्क नहीं पड़ता इसमें। ओके सर, ठीक है। थैंक यू। अभी जो दूसरा पद है वो आसन, हम लोग ने क्रियापद अध्याहृतम अस्माभिः के आसन, पितरः आसन, उसका भी षष्ठीदल संबंध, कासाम प्रजानां पितरः आसन। पुनः तस्य विशेषणम् अपि अस्ति, तासां प्रजानां पितरः आसन। केवलम् इति क्रिया विशेषणम् अपि अस्ति, अनेन इति तस्य उपयोगः भवति। इदानीं कस्मात् पितरः आसन्? केवलं जन्महेतवः। अत्र जन्महेतवः इति अस्य विशेषणः भवति, कर्तु समान अधिकरणम्। सो पितरः जन्महेतवः एव आसन्, जन्म का कारण केवल थे और कुछ नहीं करना था उन्हें। पितरः केवलम जन्म हेतवः आसन इति। अब यहां से पहले से जैसे नंबर वाइज मैंने किया है, तासाम प्रजानां पितरः केवलम जन्म हेतवः आसन। अस्तु, अवगतं खलु? आं महोदय। संपूर्ण अन्वयं वयं कुर्मः। प्रजानां
विनयाधानात् रक्षणात् भरणात् अपि सः प्रजानां पिता आसीत्। 2 times प्रजानाम् आगच्छति महोदय। कुत्र? प्रजानां प्रजानां विनयधानात्, इदानीं प्रजानां पिता आसीत्। दिस् इस् फार् अण्डर्स्टाण्डिङ्ग्। अत्र तासाम् एव अपि सः पिता, प्रजानाम् एव अत्र मया लेखनीयम् आसीत्। अस्तु, प्रजानां विनयाधानात् रक्षणात् हरणात् अपि सः पिता आसीत् अभूत् इति च अर्थः। तासां पितरः तु केवलं जन्महेतवः आसन्, अभूवन्। यहाँ एतस्मिन् तु इति अपि नास्ति अत्र, परन्तु सम्यक् अवगमनाय मया लिखितमस्ति। कंसे लेखनीयम् इति भवति। प्रजानां विनयाधानात् रक्षणात् भरणात् अपि सः पिता आसीत्। तासां पितरः तु केवलं जन्महेतवः आसन्। अवगच्छन्ति वा सर्वे? आं महोदय। आम् आं महोदय। अस्तु, अन्वयार्थं वयं पश्यामः। प्रजानाम् इत्युक्ते किं? जनानां, सब्जेक्ट्स्। विनयाधानात्, सन्मार्गे प्रवर्तनात्, केवलं शिक्षा न परन्तु सम्यक् शिक्षा तस्य प्रदानं करणीयम्। A value-based education, not just giving any sort of education, value-based education. यस्मात् ते अग्रे गत्वा सम्यक् लाभम् अपि प्राप्तुं शक्नुवन्ति, स्वकीयव्यापारम् अपि कर्तुं शक्नुवन्ति, या रोजगारम् अपि कर्तुं शक्नुवन्ति। विनयस्य शिक्षायाः आधानात् अथवा कारणात् विनयशीलः अपि भवेयुः, तेषां दोषान् अपि परिष्कृत्य तेषां शिक्षणं, तेभ्यः शिक्षणम् अपि ददाति। तेषां दोषाः अपि परिष्करोति इति। रक्षणात्, विपत्तिनिवारणात्, चौर्यादिभ्यः त्राणात् इति। भरणात्, पोषणात्, अन्नपानादिभिः पोषणात्। सः पिता अभूत्, दिलीपराजः प्रजानां पालकः अभवत् इति अर्थः। तासां पितरः इत्युक्ते जनानां जन्मदातारः, ये प्रजाः आसन् तेषां जन्मदातारः, केवलं जन्महेतवः, नाममात्र पितरः, पालकः इति। तस्य कोऽपि दायित्वं नासन् इति। सर्वाणि कार्याणि राजा एव कुर्वन्तः आसन् इति अर्थः। इदानीं व्याकरणंशाः वयं स्वीकुर्मः। विनयाधानात् इति समस्तपदमस्ति। विनयस्य आधानं, विनयाधानं, विनयस्य आधानं, विनयाधानं, तस्मात्। सो विनयस्य आधानम् इत्युक्ते षष्ठी तत्पुरुष समास। इदानीं infusing good morals, good moral education or value-based education. What is the meaning? What is the overall shabda like? Akaranta napunsakling panchami ekvachanam. Vinayadhanam iti shabdah anantaram tasmat vinayadhanat panchami vibhakti ekvachanam. पुनः जन्म हेतवः, जन्मनः हेतवः, षष्ठी तत्पुरुष समास। पुनः जन्मनः हेतवः, उकारांत पुल्लिंग जन्म हेतु शब्द प्रथमा बहुवचनम्। प्रजानाम्, अत्र प्रजायन्ते इति प्रजाः, तासां,
अत्र प्रजा इत्युक्ते सब्जेक्ट अपि भवति, प्रजा इत्युक्ते सन्ततिः अपि भवति. So Dilipa, being the king, he was treating his subject as their own children only. So that is why here we are using prajayante iti prajaha. So like his own santati. Tasam. Now akaranta praja shabda षष्ठी बहुवचन स्त्रीलिंग शब्द. प्र उपसर्गेण सह जन धातोः प्रयोगः अत्र. प्र उपसर्ग जन धातु एन टाप प्रत्यय प्रजा. पुनः रक्षणात् रक्षणम् अकारांत नपुंसकलिंग पश्चिमी एकवचनम रक्ष इति धातोः ल्युट् प्रत्यय. ल्युट् प्रत्यय. भरणात् भरणम् इति अकारांत नपुंसकलिंग पंचमी एकवचनम भ्रू इति धातोः ल्युट् प्रत्यय. अपि अव्ययम सह दकारांत तद शब्दः पुल्लिंग प्रथमा एकवचनम. पिता ऋकारांत पुल्लिंग प्रथमा विभक्ति एकवचनम. पितरः ऋकारांत पुल्लिंग प्रथमा बहुवचनम. तासाम तासाम का शब्दः तत् शब्दः स्त्रीलिङ्गः षष्ठी बहुवचनम्. उत्तमम्. तकारांत तद शब्दः स्त्रीलिंग षष्ठी बहुवचनम्. उत्तमम्. एतावत् पर्यन्तं शङ्का अस्ति वा? न महोदय. मान्य एक प्रश्नः अस्ति. हाँ वदतु भवान्. मान्य जन्म हेतु के लिए आपने क्या प्रश्न पूछा, मतलब क्या प्रश्न किया वहाँ पे अन्वय क्रम में? कीदृशः तस्य कारणं किं? कर्तु समान अधिकरण है. जैसे आपको कीदृशः, जैसे पिता जैसे बोला कि पिता तो था नहीं, वो तो कीदृशः उसमें भी आप कर सकते हैं. पितरः कीदृशः केन कारणेन पितरः तस्मात् कारणं किम, ये भी आप कुछ भी कारण कर सकते हैं क्योंकि कर्ता के विषय में आपको प्रश्न करना है. ठीक है ना. कीदृशः पितरः जन्म हेतव पितरः. कीदृशः बहुवचन में होगा. ओके मान्य, धन्यवाद. स्वागत. अन्य कोऽपि प्रश्न? महोदय निकुंज महोदय. हाँ जी वदतु. ये रक्षणात् वर्ड ये पंचमी कैसे हुआ? तो आपादान को दिखाता है ना. हाँ रक्षणात् रक्षण के लिए. रक्षण जब कोई भी आप भरण पोषण करते हैं तो हमेशा ये शब्द आता है उसमें पंचमी लगती है. ये आपको इसमें जब भी शब्द आता है धातु का, किसी से भय से रक्षण करवाना होता है तो हमेशा पंचमी आती है. लेकिन ना सेंस कुछ कुछ संप्रदान जैसा है ना. हाँ के लिए शब्द आप हाँ के लिए कर सकते हैं, लेकिन किस हम लोग यहाँ क्या पढ़ रहे हैं कि जो भय के कारण है उससे रक्षा करने के लिए. वो भय के जो कारण है, जैसे शत्रु का आक्रमण हुआ या कुछ भी हो, उससे रक्षा करने के लिए, तो उसके लिए हम लोग ने पंचमी किया है. भरणात् पंचमी ही आएगी इसमें. क्योंकि ये पंचमी हम लोग कारण के लिए भी दिखा रहे हैं. कस्मात् कारणात् भी बोल सकते हैं. उसमें हम लोग कस्मै कारण ही नहीं बोल सकते, कारणाय नहीं बोल सकते हैं. जब किसी को कारण बताना पड़े क्यों है वो पिता. हम लोग ने यहाँ पर पहले देखा, पहले आप फर्स्ट पिक्चर में आप देखिए, आसीत् सह पिता, प्रजानां पिता आसीत्. कस्मात् कारणात् सह पिता आसीत्. Why he was called a pita? So these are the three reasons. Bharanat, Poshanat, Rakshanat. That is why it is in Panchami. Kasmat Karanat. The question is in Panchami Vibhakti, so the reply should also be in the Panchami Vibhakti. हाँ, हम लोग इसमें दो तरह से दिखा सकते हैं. केन कारणेन अथवा कस्मात् हेतु अथवा कस्मात् कारणात्. हेतु और कारण. अब क्वेश्चन पूछे क्या काम से, किस लिए आपने ये किया, तो केन कारणेन अथवा कस्मात् कारणात्
कस्मात् हेतुः हम लोग बोल सकते हैं जब हेतु शब्द का प्रयोग करना हो आपको तो। ठीक है, इस श्लोक में कोई प्रॉब्लम है आपको? ल्यूट ल्यूट प्रत्यय का ल्यूट एक प्रत्यय होता है जिसमें आप भाव आप उसको प्रदर्शित कर सकते हैं। जैसे बालकः पाठम पठति। ठीक है, जब हम बालक पाठम पठति हम कलो करेंगे, जब उसमें भाव क्या आया, जब हम ल्यूट प्रत्यय करेंगे तो पाठ जो शब्द है उसको हम लोग षष्ठी विभक्ति में करेंगे। बालकः पाठस्य पठनम करोति। पठनम जो है वो उसका भाव दिखा रहा है। तो जो मूल जो कर्म पद है उसमें षष्ठी विभक्ति हो जाएगी। सो बालकः पाठम पठति, तो कर्म पद है आपको पाठम, तो पाठम इति ये शब्द में षष्ठी विभक्ति लगी पाठस्य, और जो उसका भाव कर दिया पठनम करोति। सो यहाँ पर जैसे लिखा है कि दिलीपः सर्वान् रक्षति, तो रक्षति तो उसमें कम सर्वेषां रक्षणं करोति। सर्वान् रक्षति कर्मपदस्य षष्ठी षष्ठी विभक्ति रूपं परिवर्तनं भवति। हाँ, अनन्तरं भाव इति भावरूपेण भाव, लुट् प्रत्यांत शब्द आगच्छति। So first karmapada will be converted. Karmapada have dvitiya vibhakti, so we have to change from dvitiya to sixth, and then we have to adding the bhava of lut pratyanta shabda we have to add. So pathanam, pathasya pathanam, or jananam rakshanam. Janan rakshati, parantu jananam rakshanam karoti. One easy advantage of this using lut pratyaya is we have to use remember only karoti shabda and asti shabda. Asti bhavati only will be very easy shabda to make rather than using the form of the kriya padam. Rakshati maybe the lat lakar arakshat, वो भी आपको आ जाएगा अरक्षत। लेकिन आप यदि आपको सिर्फ आपको जब ल्यूट में आपको करना है तो पाठस्य पठनम करोति अकरोत सिर्फ आप एक वान का आप इसमें कर सकते हैं। आपको करोति शब्द का जो है कृ धातु का आपको रूप याद रखना है, तो बाकी सभी का आपको याद आ जाएगा। ठीक है, जैसे आप करोति शब्द है वो उसमें अक्रोध भी कर सकते हैं, या इसमें आपको रक्षति का भी आपको अरक्षत करके याद रखना पड़ेगा। ये आपको इजी प्रयोग है, ये हम लोग को संभाषण के टाइम में सिखाया गया था, लेकिन ये प्रत्यय का नाम मालूम नहीं था हम लोग। तो ल्यूट प्रत्यय। एकवारं वयं श्लोकं पठामः। श्लोकस्य पठनं कुर्मः। प्रजानां विनयाधानात् रक्षणात् भरणादपि सपिता पितरस्तासां केवलं जन्म हेतवः। अस्तु, 25तमः श्लोकः। अस्तु, स्थित्ये दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामो तस्यास्तां धर्म एव मनीषिणः। स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये अप्यर्थकामो तस्यास्तां धर्म एव मनीषिणः। कः का वा वदति मया सह? अनेकोऽपि प्रयत्नं करोतु, शनैः शनैः। अहं वदामि। कृष्णप्रिया भगिनी आदौ भवती वदति, अनन्तरं वाणी भगिनी अपि वदति। अस्तु, अन्ये सर्वे जनाः म्यूट् भूत्वा तस्य उच्चारणं कुर्युः। स्थित्यै दण्डयतो दण्ड्यान्, द्विवारं पठेयुः। स्थित्यै दण्डयतो दण्ड्यान्, स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये, परिणेतुः प्रसूतये, परिणेतुः
प्रसूतये। आपने जिह्वा मूल्य का यूज किया, ये उपधमानीय है, आपको हाँ, यहां से नहीं बोलना है, यहां से बोलना है ना। परिणेतु प्रसूतये। परिणेतु प्रसूतये। हाँ, परिणे अप्यर्थकाम, हाँ बोलिए, अब पूरा एक साथ में बोलिए। स्थित्यै दण्डयतो दण्ड्यान् परिणेतु प्रसूतये। परिणेतु प्रसूतये। परिणेतु प्रसूतये। अप्यर्थकामो तस्यास्ताम्। अप्यर्थकामो तस्यास्ताम्। एकवारम्। अप्यर्थकामो तस्यास्ताम्। धर्म एव मनीषिणः। धर्म एव मनीषिणः। धर्म एव मनीषिणः। उत्तम। वाणी भगिनी। आं मन्ये। एक निमिष। स्थित्यै दण्डयतो दण्ड्यान्। स्थित्यै दण्डयतो दण्ड्यान्। स्थित्यै दण्डयतो दण्ड्यान्। परिणेतुः प्रसूतये। परिणेतुः प्रसूतये। परिणेतुः प्रसूतये। अप्यर्थकामौ तस्यास्ताम्। अप्यर्थकामौ तस्यास्ताम्। अप्यर्थकामौ तस्यास्ताम्। धर्म एव मनीषिणः। धर्म एव मनीषिणः। धर्म एव मनीषिणः। अप्यर्थकामो तस्यास्तान् धर्म एव मनीषिणः। अप्यर्थकामौ तस्यास्ताम्। धर्म एव मनीषिणः। मैंने अभी जो सेकंड लाइन बोली, इसमें मैंने उच्चारण थोड़ा चेंज किया, आपको मालूम पड़ा? नहीं हम माने, लोग नहीं जब माने। जब लोग हम स्टॉप करते हैं, जैसे अप्यर्थ कामो तस्यास्ताम, आस्ताम में हम लोग स्टॉप हुए, हम लोग ने यति ली, तो हम लोग मकार का उच्चारण करेंगे, क्योंकि उसके बाद में कोई शब्द नहीं है हम लोग के लिए, ठीक है। लेकिन अब जब हम साथ में बोलते हैं तो धर्म शब्द भी साथ में आता है ना, तो वो कौन सा तवर्ग में पड़ता है, तो तवर्ग का पंचम वर्ण जो है उसका उच्चारण होगा, जो अनुस्वार का उच्चार है वो ना तवर्ग का ना पंचम वर्ण, त थ द ध न, ना, हाँ। है ना। तो अब हम साथ में जो बोलेंगे श्लोक, तो अप्यर्थ कामो तस्यास्तान धर्म एव मनीषिणः, तब हम ताम नहीं बोलेंगे, जब हमको रुकना है तभी हम ताम करके छोड़ेंगे, जब हम अवगतम रुके महोदय। नहीं है कंटिन्यूस बोलेंगे पंचम अक्षर के लिए। हाँ, अप्यर्थकामौ तस्यास्तान् धर्म एव मनीषिणः। उत्तमम्। पदच्छेदः इदानीं मया क्रियते, अत्र पश्यन्तु। स्थित्यै दण्डयतः दण्ड्यान् परिणेतुः प्रसूतये अपि अर्थकामौ तस्य आस्तां धर्मः एव मनीषिणः। अस्तु, सन्धि विच्छेदं का करोति? अहं करोमि वा महोदय? अहं करोमि वा भुवनेश्वरी? हाँ, भुवनेश्वरी भगिनी, भगिनी करोतु। प्रथमं वारे नमस्ते। आगच्छति वा? बहुदिनकालेभ्यः आगच्छति वा? आं महोदय। हाँ, करोतु। दण्डयतो दण्डयान्। दण्डयतो, अत्र दण्डयतः विसर्गस्य उत्वं भवति। तेन कारणेन अनन्तरं पदस्य प्रथम अक्षरं मृदुव्यञ्जनम् अस्ति, अतः उत्वं भवति। अनन्तरं गुणसन्धिः अपि भवति, अकारः उकारस्य गुणसन्धिः। दण्डयतो दण्डयान् परिणेतुं प्रस्तुतये अपि अर्थकामौ। अपि अर्थ, अत्र एण् सन्धिः अस्ति। उत्तमम्।
इकारः अकारः एण् सन्धिः अस्ति अनन्तरं तस्य आस्तां सवर्णदीर्घसन्धिः अस्ति उत्तमं तस्य आस्तां धर्म एव मनीषिणः अतएव महोदय नास्ति वा अत्र धर्मः अस्तु धर्मः एव आं महोदय क्षम्यतां धर्मः एव विसर्गस्य लोपः अस्ति स्वराक्षरं भवति अतः विसर्गस्य लोपः हा अत्रापि पश्यतु यथा यतोहि अत्र सन्धिः न क्रियते परन्तु ऑप्शनल सन्धि सर्वदा भवति विपुद्मानीय वा जिह्वामूले वा अस्माभिः लेखनीयं यत् परिणेतुः प्रसूतये उपद्मानी विसर्गस्य उपद्मानीयः अत्र अस्तु आम् अवगन्तुं शक्नुवन्ति खलु सन्धिविषये अस्तु इदानीं सामान्यार्थस्थित्यै इत्युक्ते लोकरक्षणाय स्थितिः इति रक्षणं लोकानां रक्षणं सः दण्डयान् दण्डयति स्म ये अपराधिनः सन्ति दिलीपः तान् दण्डयति तदपि आवश्यकं भवति यतोहि यद् न दण्डयति चेत् अराजकता प्रसार्यते राज्ये अतः लोकरक्षणाय सः दण्ड्यान् दण्डयति परन्तु एतदपि सः मनसि स्पष्टीकरोति यद् अदण्ड्यान् न दण्डयति यः दण्डस्य पात्रं न भवन् तेभ्यः दण्डं न विदधाति so he was punishing only the guilty and not the what we can say innocent people. In what we say we find in the current state yatha aparadhinah api muktah bhavanti ye niraparadirah santi te dandam adhigacchati atopi pantu tasmin kale dilipasya kale evam nasit सः राजा दिलीपः केवलं दण्ड्यान् एव सदण्डयति स्म इत्युक्ते दण्डयतः इत्युक्ते अत्र शत्रान्तरूपं दण्डयन् इति दण्डयत् शब्द शत्रान्तरूपं तस्य षष्ठी विभक्तिः परिणेतुः प्रसूतये केवलं परिणेतुः परिणयं करोति अत्र विवाहं करोति इत्यर्थः केवलं केन कारणेन किमर्थं विवाहं करोति प्रसूतये केवलं सन्तानप्राप्त्यर्थं वयं पूर्वस्मिन् कस्मिंश्चित् श्लोके अपि दृष्टवन्तः प्रजायै गृहमेधिनां तो रघूणाम् अन्वयं वक्ष्ये एतत् कूलकम् अस्माभिः अधीतं खलु तस्य किम् आसीत् सत्याय क्षम्यताम् इदानीं मनसि न आगच्छति परन्तु तस्मिन् एव श्लोके आसीत् प्रजायै गृहमेधिनां त्यागाय संभृतार्थानां सत्याय मितभाषिणां यशसे विजिगीषूणां प्रजायै गृहमेधिनां रघूणाम् अन्वयं वक्ष्ये इति श्लोकः आसीत् अष्टमं श्लोकं स्यात् मन्ये अस्तु तर्हि केवलं सन्तानाय एव ते विवाहं कुर्वन्ति अत्र परिणयः इति वयं शब्दः प्राप्नुमः परि उपसर्गेण सह नी धातु परिणयति यदा अग्नि अस्ति तस्मात् परिसरे वयं यदा विवाहः भवति चेत् तथा भ्रमामः अटामः खलु तस्मात् परिणयति सो केवलं सन्तानाय एव ते सः विवाहम् अकरोत् सर्वे रघवः तादृशमेव आसीत् प्रजायै गृहमेधिनां प्रजानां कारणात् एव से गृहं मेधन्ते इति अर्थः इदानीम् आस्ताम् इति तत्र क्रियापदमस्ति आस्तां का धातु भुवनेश्वरी भगिनी वक्तुं शक्नोति वा
था धातु पुनः एकवारं था धातु न आस्तां कृष्णप्रिया भगिनी वाणी भगिनी धातु महोदय अस् धातु वा अस् अस् धातु महत् आसीत् आस्ताम् आसन् अस् आसीत् आस्ताम् आसन् द्विवचन प्रयोगः सामान्य रूपेण अस्माकं मनस्सु द्विवचन रूपाणि न तिष्ठन्ति आसीत् वयं जानीमः आसन् जानीमः परन्तु द्विवचनं न तिष्ठन्ति तर्हि सर्वदा मनसि स्थापयतु इदानीं यत् द्विवचनम् अपि प्रयोगः करणीयः अस्तु तर्हि परिणेतुः प्रसूतये सन्तान प्राप्त्यर्थम् एव ते विवाहम् अकुर्वन् अथवा सः दिलीपः अकरोत् इति अर्थः आस्तां तर्हि आस्तां यदि द्विवचनान्त अस्ति रूपम् अस्ति चेत् तत् कर्ता अपि द्विवचने एव भवेत् तर्हि अर्थकामौ आस्ताम् अर्थकामौ आस्तां कस्य अर्थकामौ तस्य अर्थकामौ आस्तां किमिव आस्तां धर्म एव आस्तां तस्य मनीषिणः बुद्धिमानसः सः दिलीपः बुद्धिमन्तः स दिलीपः तस्य अर्थः तथा कामः अस्माकं शास्त्रेषु चत्वारः पुरुषार्थाः कथिताः खलु धर्म अर्थ काम मोक्ष धर्म एतदपि एकम् अस्माकम् अस्ति चेत् तत्र काम तथा अर्थ अपि अस्ति सः कथं तस्य उपभोगं करोति सः अर्थं स्वीकरोति प्रजाभ्यः अर्थं स्वीकरोति परन्तु स्वस्मै कृते स्वस्मै न केवलं प्रजानाय कल्याणाय एव सः प्रजाभ्यः करं स्वीकरोति तस्य कोऽपि लालसा नासीत् यत् मम कृते एव अहं स्वयं सर्वम् एव अहं स्थापयामि अन्येभ्यः न ददामि इति केवलं प्रजाकल्याणाय एव स सर्वेभ्यः करमपि स्वीकरोति राजः आसीत् चेत् तस्य धर्मस्य आवश्यकता वर्तते न वक्तुं न शृणोमि भगिनी अस्तु किमुक्तम् अस्तु इदानीं अप्यर्थकामौ तस्य आस्तां तस्य अर्थकामौ अपि धर्म एव आस्तां सो धर्म अर्थ काम मोक्ष अस्तु तस्य धर्मम् अपि स अर्थः कवि अपि सर्वेभ्यः प्रजाभ्यः स्वीकरोति परन्तु तस्य उपभोगः स्वस्य कृते न करोति उपयोगः अत्र कामः अपि सः उपभोगः करोति परन्तु किमर्थं कामः इत्युक्ते राजा आसीत् तस्य कामः अपि भवेयुः चेत् तस्य राज्यवर्धनाय भवति प्रजाकल्याणाय इच्छाः भवन्ति खलु केवलं भोगविलासाय इति कामः न परन्तु अस्य इच्छाः अपि भवन्ति अस्मिन् सन्दर्भे कविः वदति तस्य अर्थः काम अपि धर्म एव भवति तस्य कृते he was also taking artha and kama like his own dharma just because he has to protect his dharma और उसको जैसा अपने धर्म को अंगीकार करना है वो ऐसे अर्थ और काम दोनों को ही अपने आप को वो उसी को उपभोग करता था जैसे यही मेरा धर्म है ऐसे पार्ट ऑफ हिज धर्म ही वाज प्रैक्टिसिंग देम बोथ मनीषिणः विद्वान् आसीत् इदानीं सर्वे षष्ठ विभक्त्यान्तः पदानि सन्ति अत्र दण्डयतः परिणेतुः तस्य मनीषिणः so this will all become the visheshana of tasya dilipasya we will come when we will do the anvaya atra samanya arthah pashyantu
लोकमर्यादा रक्षणाय रक्षणाय अपराधिनाम अपराध अनुसारम दंडदानात्। लोकमर्यादा रक्षणाय अपराधीनाम अपराध अनुसारम दंडदानात् संतान इच्छाएव विवाह संस्कार कारणात् संतान प्राप्त्यर्थम एव ते विवाहम् अकरोत्। तस्य दिलीपस्य तादृशस्य दिलीपस्य अर्थकामो अपि धर्मः एव आस्ताम्। So he was both artha and kama was like a dharma to him. So dharma, artha, kama, moksha. So he was keeping dharma as a main object, and all other three were revolving around the dharma. So according to Dilipa, he was definitely taking kara from the praja, but not for his own, not for accumulating of wealth, his wealth, but for the general benefit of the people. And he married definitely for the santana prapti, not for engaging into the bhoga vilasa. Iti artha, because he was seeing both these as a part of attainment of a dharma. His main objective was dharma, and he was using artha and kama to attain that dharma. So tasya dilipasya artha kamo api dharma eva astam. अवगन्तुं शक्नुवन्ति वा? एतावत् पर्यन्तं शङ्का नास्ति? सरलः श्लोकः एव अस्ति। आङ्ग्लभाषायां यदा वदामि, he was wise and all his actions, desires and life were according to rules laid down by dharma. Dharma doesn't mean religion. Please note that whatever is said in the Shastra and whatever his Raj Dharma was saying, according to that, not that he was Hindu or he is to Kshatriya, but because he is a Raja, he has a dharma of being a Raja, Raj Dharma. So he has to practice that dharma ahead of everything. He may be a Hindu, he may be worshipping any god, but for him the main dharma was the Raj Dharma. And because of the Raj Dharma, he was protecting his subject like a pita protecting their children. Okay. So even the attainment of two objects like artha and kama was to him the attainment of the third or dharma. He attained the two objects as a part of the dharma, part of the third. So dharma was the main thing for him, and he was attaining or fulfilled artha and kama as a part of reaching to that dharma. Now, Dilipa did not extort money from his subjects to swell his treasures, nor did he give himself to the sensual pleasures in such a way as to infringe spiritual law or dharma. Here it is law, dharma, the Raj Dharma. So for him, the Raj Dharma was over and above everything, even his personal self. अवगन्तुं शक्नुवन्ति खलु? एतस्मिन् सन्देहः अस्ति वा? महोदय, English meaning मध्ये Dilipa did not extort money from his subjects to swell his treasure. Which padam श्लोकस्य एतत् अर्थं भवति महोदय? अपि अर्थकामो तस्यास्तां धर्म एव मनीषिणः. So this is just a carrying over from the previous shloka. Thus the meaning is just a part of the referential context. अस्तु महोदय. प्रजाभ्य अर्थं स्वीकृतवान्, प्रजायै एव अर्थं स्वीकृतवान् अस्माभिः पूर्वं कृतं खलु? श्लोकस्य अर्थम् अस्माभिः अवगतम्. So he just referred to that shloka, and because he referred in the earlier shloka, so he just
referred by artha kama. He was like a dharma. He was practicing artha and kama like a dharma only. Okay, now bhavartha. शिष्ट रक्षणम, शिष्टानां रक्षणम, दुष्ट शिक्षणम, ये अपराधिनः सन्ति तेषां दण्डनम अपि क्षात्र धर्मः भवति, क्षत्रिय धर्म भवति। तद अनुसारेण दिलीप चक्रवर्ती लोकरक्षणाय, वयं पदम अस्माभिः दृष्टं खलु, स्थित्यै, स्थित्यै तो लोकरक्षणम, दिलीप चक्रवर्ती लोकरक्षणाय अपराधिषु यथापराधम दंड विधानम अकरोत्, सम्यक् दंडम अपि विदधाति। वंशवर्धनाय संतान कामना इति राजकुलोचितं धर्म पालयितु कामः सः विवाह संस्कार संपन्न जातः। अत्र एकः विशिष्टपदमस्ति, पालयितु कामः। अर्थः अवगन्तुं शक्नोति वा? Palayitu commit to produce good children. No, it's not हाँ, पालयितु। देश रक्षणार्थं महोदय। धर्म पालन के Palayitu लिए kamah. नहीं, They पालयितु maintain, he धर्म maintains का, his नो हिंदी में pleasure. जी बोलेंगे धर्म का आचरण करना। हम आचरण लोग फॉलो करते हैं ना, वी आर, इफ यू फॉलो अ पर्टिकुलर रीजन, सो वी से धर्म पालयति, धर्मम पालयति। नाउ just I wanted to pinpoint this particular pada formation, palayitu kamaha. How does this padam is made? So basically it is a tuman pratyanta shabda. And kama iti shabdasya, when a tuman pratyanta shabda is having kama as following by kama iti shabdam padam, so आदौ अस्माभिः दृष्टं यत् पठितुं गन्तुं नकारस्य लोपः भवति। तुमुन् प्रत्यये नकारस्य इत् संज्ञा भवति, नकार लोपः भवति। परन्तु यदा काम इति पदम् आगच्छति चेत् मकारस्य अपि लोपः भवति। ध्यानेन शृण्वन्तु, यदा काम इति पदम् आगच्छति चेत् तदा नकारस्य लोपः तु पूर्वमेव अभवत्, मकारस्य अपि लोपः भवति। तर्हि पालयितुम् इच्छति, तर्हि पालयितु कामः। गन्तुम् इच्छति, गन्तु कामः। पठितुम् इच्छति, पठितु कामः। एतत् समस्तपदं महोदय। This is a single padam, it's not a pad. This is अन्वयः, कामः कामः कामान् भवति एव, परन्तु this is used as a विशेषण to the कर्ता। बालकः पठितु कामः अस्ति, like we say in the sannanta pratyayah, पिपठिष्यति पिपठिषुः, बालकः पिपठिषुः अस्ति, तादृशमेव बालकः पठितु कामः अस्ति। But we should not write these words separately. No, it is a simple same word, same padam. word. Okay. Padam is same. We cannot write a pathitu here and kama here. No, it is the same word. Then only it gets dropped. Otherwise, not. Artham different. No. You want to, what you intend to do. Vidyalayam kimartham gacchati, pathitum vidyalayam gacchati. Tari balakah pathitu kamah asti. Balakah vidyalayam pathitu kamah asti. अथवा पठितु कामः गच्छति, किमर्थं वयं स्वीकर्तुं शक्नुमः। वदतु, प्रश्नः अस्ति वा? एतत् पदस्य नाम किं महोदय? नाम एकं सन्नन्त इति पठितुम् इच्छति मीन्स् सन्नन्त इति वक्तुं शक्यते न, इति एक कारिका, किं वदामि, व्याकरणस्य विशेष व्याकरणस्य पदम् आसीत्, अतः एतेन कारणेन या मया प्रकाशितः यत्
पश्यत् पदस्य निर्माणं कथं भवति. So this is a special padam. So I thought to bring a light on this type of usage. अस्तु So महोदय. you can also use it in a daily life. So it will improve your bhasha. Now that you are many of us have completed Kovida, so these type of words should you use on the daily basis. Bhasha praudhata api vardhati. महोदय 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 न श्रूयते भगिनी. पठितु कामः इत्युक्ते पढ़ने के लिए पठितु कामः. हाँ, पठितुम् इच्छति. श्रूयते वा भगिनी? अश्रूयते महोदय. श्रूयते वा महोदय? आपका प्रश्न था, समझ में आ गया, उसका प्रश्न का जवाब मिल गया आपको? नहीं, मैंने नहीं सुना महोदय, अंतर्जाल समस्या. पुनः एक बार प्रश्न करिए. मतलब पढ़ने के लिए, यही है ना? पढ़ने की इच्छा. हाँ, पढ़ने की इच्छा, करने के लिए, पढ़ने की इच्छा. पठितुम इच्छति. ओके. डिजायर टू स्टडी. हाँ, तुमन प्रत्यय जैसे डिजायर के लिए होता है, जैसे क्या करने के लिए जाता है, वो पढ़ने के लिए जाता है. तो वो जो इच्छा है आपकी, उसमें इसको हम लोग शब्द कैसे बनाएंगे? ये हम लोग ने जो ऐसा शब्द बनाया जो कर्ता का विशेषण हो गया. बालकः पठितुं कामः अस्ति. सो बालकः पठितुम् इच्छति. पाठितुं कामयते इति वक्तुं शक्नुमः. सो इफ यू वांट टू राइट इन अ सेंटेंस, पठितुं कामयते अथवा कामयति. पिपठिषु. हाँ, पिपठिषु. हाँ, पिपठिषु सन्नन्त प्रत्यय वक्तुं शक्नुमः. उप्रत्यय. So एतत् कामः इति पदं we have to use only in tumun pratyaya. No, this itself is a tumun pratyanta rupam, but only requirement is where makar is dropped only when the kama shabda is added. We cannot say patitum kama. No, we cannot write it separately. There is a single word, patitu kama or palaitu kama. Palaitum इच्छति. तो पालयितु कामः. कामनां करोति. कामयते. महोदय, insteड ऑफ इच्छति वी आर पुटिंग कामः इति पदम्. एक्साक्ट्ली. अस्तु. मम कामना अस्ति, यत् किमपि इच्छा अस्ति, कामयते हम भवामि कर्तुं शक्नोमि, अथवा इच्छाति एवमपि कर्तुं शक्नोमि. अस्तु. पुनः वंशवर्धनाय संतान कामना इति राजपुरोचितं धर्मं पालयितु कामः सः विवाह संस्कार संपन्न जातः. वंशवर्धनाय अपि करणीयम्. अस्माकं हिंदू धर्मे यदा यावत् पर्यन्तं पिण्डदानं न भवति तावत् पर्यन्तम् अस्माकं गतिः न भवति इति शास्त्रे लिखितम् अस्ति. अतः सर्वे सन्ततिः इच्छन्ति. राजा अपि तादृशमेव अस्य राज्यस्य वर्धनं कथं भवति, अनन्तरं मम अनन्तरं के आगच्छति, एतदपि तेन चिन्तनीयं खलु. तेन कारणेन सः अपि सन्तान कामयति सर्वदा. तेन कारणात् एव सः विवाहं करोति इति कविः वदति. सः धर्माचरणार्थम् एव अर्थकामो उपसेवते इत्यतः अर्थ च काम च तस्य श्रेयमार्गः साधकौ एव आस्ताम्. सो श्रेयमार्गः, सम्यक् मार्गः एव धर्मस्य मार्गः सर्वदा श्रेयस्करः भवति. तर्हि अर्थ एंड काम all became the like a sadhaka to him. He became the sadhaka, and by following taking the stride of artha and kama, he was going towards dharma. So in spite of becoming any hindrances, that artha and kama, in spite of becoming hindrances, they were helping him attaining his dharma.
they were not badhaka for him, but rather they both were helping him in attaining the dharma. So यथा अस्माभिः पूर्वं दृष्टं यथा अपराधदण्डानां रघुणाम् अन्वयं वक्ष्ये इति पंचमे श्लोके स वदति। अत्र पश्यतु मनुस्मृतेः अपि एकं श्लोकं कथितमस्ति। अदण्ड्यान् दण्डयन् राजा दण्ड्यान् सेवांश् अपदण्डयन्। अदण्डयान् दण्डयन् राजा दण्ड्यांश्चैव अपि दण्डयन्। इसमें क्या है? अदण्ड्यान् अपि दण्डयति, दण्डयान् तो दण्डयति एव। So being he is any person, any raja who is punishing both innocent people as well as the guilty people, what will happen to him? Yashah mahad apnoti, narakam cheva gacchati. Mahad apnoti, yashah api na apnoti, narakam cheva gacchati. Narakam to nischayena sa gacchati. Asmin janmani tah yashah api na prapnoti. So he will not gain any fame in this janma, but in the following janma he will definitely get a narka instead of going to swarga, because he was not doing justice to the people. अत्र प्रजायै गृहमेधिनाम् अस्माभिः श्लोकस्य तात्पर्यं दृष्टम् एव। इदानीं श्रीमद्भगवद्गीतायाम् अपि एतादृशः श्लोकः अस्ति यत् बलं बलवतां चाहं कामराग विवर्जितं धर्मा विरुद्धो भूतेषु कामोऽस्मि भरतर्षभः। तत्र कृष्णः अपि वदति, हे भरतर्षभः अर्जुनः, अहं कामराग विवर्जितं बलवतां बलमस्मि। So I am that strength inside the strong person who doesn't have any kama or raga, that any desire of, he was desire for self, but I can have desire for general good. So if I am planning to do something good for other people, and if I am having a kama and raga, and if I am having a bal, so that bala is, Krishna is saying that I am that bala in that balvatam, which is used for the good of our every people, not for the self people, self. Dharma aviruddho bhuteshu kamosmi bharatarshavaha. So aviruddha, so the person kamah bhavetum arhati, the kamah sakamah bhavet eva, parantu काम कथं भवति? प्रजाभ्यः वा सर्वेभ्यः कल्याणार्थ एव यदा भवति तस्य धर्म विरुद्धः न भवति। सः कामः अहमस्मि इति कृष्णः अपि वदति। So accordingly, अर्थ कामौ दिलीपस्य एव गुणाः आसन्, परन्तु धर्म मार्गम एव सः चलति, अनेन सः कर्मकार्थौ अपि तस्य गुणाः एव समान भावे तिष्ठन्ति इति कविः वदति। अर्थस्य अवगमनम् अभवत्। महदाप्नोति शुद्धस्य न आप्नोति, नहीं मिलेगा ऐसा, यश नहीं मिलेगा ऐसा। यशः महत् आप्नोति, न यशः न यशो आप्नोति। Now it is correct. अस्तु, इदानीं वाक्यविश्लेषणं तथा विभक्तिः। क्रियापदम् आस्ताम् इति तत्र दृष्टं दीयते यत्र। इदानीम् आस्तां प्रथमा विभक्तौ कानि कानि पदानि सन्ति? अर्थकामौ धर्मः, द्वितीया दण्ड्यान्, चतुर्थी स्थित्यै प्रसूतये, षष्ठी दण्डयतः परिणेतुः तस्य मनीषिणः। स्थित्यै दण्डयतो दण्ड्यान् परिणेतुः प्रसूतये
अप्यर्थकामौ तस्यास्तां धर्म एव मनीषिणः. Now we can start with the अन्वय. आदौ अन्वयार्थः पश्यामः, पदानाम् अर्थान् पश्यामः. स्थित्यै, स्थितिः इति रक्षणं, लोकरक्षणं. तदर्थं लोकरक्षणाय, for the purpose of लोकरक्षणं. दण्ड्यान् इत्युक्ते अपराधितः एव. निरपराधिनः कदापि न दण्डयति दिलीपः, केवलम् अपराधीनः एव दण्डयति. दण्डयतः, दण्डयन् शासनं करोति स्म. Find the culprit or the guilty people. प्रसूतये, संतान प्राप्त्यै इति एव. So for the purpose of having children. परिणेतुः, गृहस्थाश्रम प्रविष्टवतः. गृहस्थाश्रमं प्रविष्टवतः. मनीषिणः, धीरस्य. यस्य मनीषा अस्ति, बुद्धिः अस्ति, स मनीषिणः. अस्माभिः पूर्वं एकादशे श्लोके दृष्टवन्तः स्याम. वैवस्वतो मनु नाम माननीयो मनीषिणां श्लोके आसीत् खलु. तस्य दिलीपराजस्य अर्थकामौ अपि वित्तसंग्रहः च विषया अभिलाषः च इति पुरुषार्थौ अपि. सो चत्वारः पुरुषार्थाः सन्ति. धर्म, अर्थ, काम, मोक्ष. तेषु अर्थ तथा काम, अर्थ कामौ धर्मस्य एव मार्गे गच्छति. धर्म एव आस्तां, धर्म शेषतां प्राप्तौ. धर्म एव अन्तः अस्ति. यत् कोऽपि मार्गं स्वीकरोति चेत् धर्म एव तस्य अन्तिमं स्थानम् इति वक्तुं शक्नोति. इदानीं तस्य अन्वयः कुर्मः. आदौ आस्ताम् इति क्रियापदम् अस्माभिः स्वीक्रियते. यतो श्लोके अपि अस्ति आस्तां द्विवचने अस्ति चेत् अर्थकामौ इति कर्ता भवति. द्विवचने कर्ता. कस्य अर्थकामौ? तस्य. तस्य अर्थकामौ, तस्य इत्युक्ते दिलीपस्य. इदानीं पुनः किं भवति? धर्म अर्थकामो अपि धर्म भवति इति लिखितमस्ति. इदानीं विशेषणानि सन्ति. तस्य, कीदृशस्य तस्य, दण्डयतः तस्य, पुनः परिणेतुः तस्य, मनीषिणः तस्य, अर्थकामौ धर्म एव भवति. So these are all visheshana of tasya, dilipasya. Because visheshana visheshya bhava, this padam is in 6th Shashti vibhakti, so all these are in the Shashti vibhakti. Dandayataha, parinetuhu, manishinaha, all in the 6th vibhakti. Idanim dandayataha, kan dandayataha, karma padam. Dandyan dandayataha. पुनः प्रयोजनम, कस्मात् हेतु? स्थित्यै, केन कारणेन? स्थित्यै लोकरक्षणाय सः दण्डयान् दण्डयतः. पुनः का प्रयोजनम् अस्ति? परिणेतुः, विवाहस्य का प्रयोजनम् इत्युक्ते प्रसूतये परिणेतुः तस्य अर्थकामौ आस्ताम्, धर्म एव आस्ताम्. आदौ संख्या मया लिखिता अस्ति अत्र. दण्ड्यान् स्थित्यै दण्डयतः, पुनः प्रसूतये परिणेतुः, मनीषिणः तस्य अर्थकामौ अपि धर्मः एव आस्ताम्. पुनः एकवारम्. आस्ताम्, कौ आस्ताम्? अर्थकामौ आस्ताम्. पुनः कस्य अर्थकामौ आस्ताम्? तस्य अर्थकामौ आस्ताम्. पुनः संबन्धः, अर्थकामौ किमव आस्ताम् अथवा संबन्धः अत्र धर्म एव आस्ताम्. पुनः
कीदृशस्य तस्य अर्थकामौ धर्म एव आस्ताम् दण्डयतः तस्य धर्मकामौ आस्ताम् पुनः परिणेतुः तस्य अर्थकामौ आस्ताम् मनीषिणः तस्य अर्थकामौ धर्म एव आस्ताम्। इदानीं दण्डयतः कान् दण्डयतः पुनः दण्ड्यान् दण्डयतः तस्य पुनः केन कारणेन प्रयोजनं किम् तस्य दण्डनं विदधाति परन्तु तस्य कं प्रयोजनं किम् स्थित्यै लोकरक्षणाय स दण्डयति स्थित्यै दण्डयान् दण्डयतः तस्य अर्थकामौ धर्म एव आस्ताम् पुनः प्रसूतये परिणेतुः तस्य पुनः मनीषिणः तस्य अर्थकामौ धर्मः एव आस्ताम्। इदानीं पश्यामः दण्ड्यान् स्थित्यै दण्डयतः तस्य प्रसूतये परिणेतुः मनीषिणः तस्य अर्थकामौ अपि धर्मः एव आस्ताम्। So he was punishing the guilty because to protect his subject. So there will be no incomplacency among the subjects. So they cannot take it for granted. And he married for the purpose of getting children. And he was definitely Manishiraha. He was very intelligent and he was enjoying both artha and kama as a part of attaining the third dharma, which is the final attainment is dharma. Okay. Dandayan sthityai dandayatah tasya prasutaye parinetuhu manishinaha tasya arthakamo api dharmah eva astam. इदानीं व्याकरणंशाः अथवा समासः वयं पठामः दण्ड्यान् दण्डम् अर्हन्ति इति दण्ड्याः दण्डम् अर्हन्ति इति दण्ड्याः तान् उकारान्त पुल्लिङ्ग द्वितीया विभक्ति बहुवचनं यत् प्रत्ययः दण्डयतः तकारान्त दण्डयत् इति शब्दः दण्ड प्लस शत्रु प्रत्यय दंड निपातने प्लस शत्रु प्रत्यय षष्ठी विभक्ति एकवचन दण्डयत् इति प्रातिपदिकं भवति दण्डयतः इति रूपम् अत्र अस्ति षष्ठी विभक्ति रूपम् यथा भवत् इति शब्दवत् पुनः मनीषिणः मनसः ईशा मनीषा षष्ठी तत्पुरुष समास इच्छा कामना मनीषा मनीषा अस्ति अस्ति इति मनीषी मनीषी प्रथम पुरुष एकवचन मनीषा अस्ति अस्ति इति मनीषी तस्य मनीषिन् इति प्रातिपदिकं मतुमध्ये इनि प्रत्ययः मनीषिन् इति प्रातिपदिकं भवति तस्य नकारान्त मनीषीन् शब्दः षष्ठी विभक्ति एकवचनम् so these are all acting as a visheshana of tasya dilipasya अर्थ कामौ अर्थश्च कामश्च इतरेतर द्वंद्व समासः स्थित्यै स्थितिः इति इकारान्त स्त्रीलिंग शब्द चतुर्थी विभक्ति एकवचनं स्थित्यै परिणेतुः ऋकारान्त परिणेतृ शब्द षष्ठी विभक्ति एकवचनं परि उपसर्गेण सह नि उपसर्गेण सह त्रिच नि धातोः त्रिच प्रत्ययः क्षम्यतां परि उपसर्गेण सह नि धातोः त्रिच प्रत्ययः परिणेतृ शब्द परिणेता परिणेतारौ परिणेतारः प्रसूतये इकारान्त प्रसूति शब्द स्त्रीलिंग चतुर्थी विभक्ति एकवचन प्रसूतये तस्य दकारान्त तद शब्द
पुल्लिंग अथवा नपुंसकलिंग षष्ठी विभक्ति एकवचनम। धर्मः कारांत पुल्लिंग प्रथमा एकवचनम एव इति अव्ययम्। महोदय दण्डं इति पुल्लिङ्गशब्दं वा दण्डः इति एकवचनं मध्ये अस्ति वा? कुत्र अस्ति? अत्र दण्डः न, इट्स् नाट् अ स्टिक्, दण्डः लैक् अ पनिश्मेंट। पनिश्मेंट। आं महोदय। दण्डं, दण्डं। दण्डं प्रथमा विभक्ति मध्ये दण्डम् इति भवति वा? देन् नपुंसकलिङ्गं न महोदय, दण्डम् इत्युक्ते? हाँ, दण्डं न, यत् दण्डम् अर्हति ते दण्ड्यः, यत् प्रत्यय दण्डं प्लस यत् प्रत्यय दण्ड्य इति शब्द प्रातिपदिकम्। ओके, अस्तु महोदय। दण्ड्याः इस् अ प्रातिपदिकं बहुलिंग बहुवचनं। दण्ड्यः इति प्रातिपदिकं, दण्ड्यः इति प्रथमा विभक्ति रूपम्। हाँ महोदय। दण्ड्यः, दण्ड्यौ, दण्ड्याः। क्षम्यतां महोदय, दण्डं शब्दे दण्ड्य यकारम् आगच्छति वा? तत्र यत् प्रत्यय भवति अत्र। अस्तु महोदय, अस्तु, धन्यवादः। ये दण्डयितुं योग्याः, तो योग्य होने के कारण में यत् प्रत्यय लगता है। अस्तु महोदय। तर्हि पंचविंशतितमः परिणेतुः पुल्लिंग वा स्त्रीलिंग? ऋकारान्त शब्दः। ऋकारान्त पुल्लिंग शब्द। पुल्लिंग। अस्तु, कोऽपि सन्देहः अस्ति वा एतस्मिन् श्लोके? सर्वे अवगन्तुं शक्नुवन्ति खलु? आम् महोदय। आम् महोदय।